त्रिराचामेत् त्रिराचामेत् द्विः परिमृज्य सकृदुपस्पृश्य यत्सव्यम् पाणिम् पादौ प्रोक्षति शिरः चक्षुषि नासिके श्रोत्रे दधिक्रावण्णो अकारिषम् जिष्णोरश्वस्य वाजिनः सुरभिनो मुखाकरतु प्रण आयुगुंषि तारिषतु आपोहिष्ठा मयो भुवः तान ऊर्जे दधातन महेरणाय चक्षसे यो वः शिवतमो रसः तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमामवः यस्य क्षयाय जिन्वथ आपो जनयथाचनः हिरण्यवर्णाः शुचयः पावकाः यासु जातः कश्यपो यास्विन्द्रः अग्नीया गर्भम् दधिरे विरूपाः तान आपः शग्नस्योना भवन्तु यासागुं राजा वरुणो याति मध्ये सत्यानृते अभपश्यन् जनानाम् मधुश्च्युतः शुचयो याः पावकाः तान आपः शग्नस्योना भवन्तु यासा अन्धे